श्रीमद् भगवत गीता अथ सप्तमोऽध्याय ज्ञान विज्ञान योग संस्कृत मूल। श्री भगवानुवाच मय्यासक्तमनां पार्थं योगं युज्यन्मदाश्रय असंशयं समग्रं मां यथा ज्ञास्यासि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञत्वा ने भूयोऽन्ये ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यदति सिद्धये यततामपि सिद्धीनां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो अनलो वायुं खं मनो बुद्धिरेव च अहंकार इति मे न प्रकृतिरष्टदः। अपरेयमितस्त्वन्यां प्रकृति विद्धि मे परां ज्योभूतां महाभावो येदं धारयते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगत् प्रभवं प्रलयस्ततः। मत्तं परतरं नान्य किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणाय। रसोऽहमाप्सु कौन्तेय प्रवास्मि शशिसूर्ययो प्रणवं सर्ववेदेषु शब्दं खे पौरुषं निरसु। पुण्यं गन्धपृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपस्सास्मिषु तपस्विषु। बीजं मां सर्वभूतानां विद्यें पार्थव सनातनं बुद्धिं बुद्धिमतामस्मि तेजस्तेजस्विनामम्। बलं बलवतां त्वां कामरागविवर्जितं धर्मविरुद्धभूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसा तामसाश्च ये मत्तं ये वेत्ति तान् वेत्ति नित्यमहं तेषु मे मयि। त्रिभिर्गुणमये भावैरेवि सर्वमिदं जगत् मोहितं नाभिजानाति मामव्यये परमव्ययम्। देवी सां गुणमयी महमाया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढां प्रपद्यन्ते नराधमा माया परिता ज्ञानाम् आसुरं भावमाश्रिते। चतुर्विधा वदन्ते मां जना सुकृतो अर्जुन आर्थो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञाने नित्ययुक्तम् एकभक्तिर्विशेष्यते प्रियो ये ज्ञानिनो नित्यर्थं मम सच मम प्रिय। उदारा सर्व एव एते ज्ञानी त्वात्मैव मे मतम् आस्थितः स युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामान्ति ज्ञानवान् मां प्रपद्यते वासुदेवं सर्वमिति समात्मा सुदुर्लभ। कामैस्तैतैरीतज्ञाना प्रपद्यन्त्यन्यदेवता तं तं नियममास्ताय प्रकृत्या नियता स्वयम्। यो यो यां यां तनुभक्तं श्रद्धयार्चितुमीच्छति तस्याचला श्राद्धं तामेव विदधाम्यहम्। सतया श्रद्धया युक्त तस्याराधनामीयते लभते च ततः कामान् मय्येव भीतान्वितान्। अन्तवत्तु फलं तेषां भवति अल्पमेधसाम् देवतां देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मनन्यन्ते मामबुद्धय परं भावमजानातो मामप्येमनोत्तमम्।
नाम प्रकाशं सर्वस्य योगमाया समावृत्य मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छादेशसमुत्थीनं द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तत्त्वगतं पापं जनानां पुण्यकर्मणां ये द्वन्द्वमोह निर्मुक्तां भजन्ते मां दृढव्रत जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विद्युः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिबोधादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकाले च मां ये विदुर्युक्तचेतसि। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमो अध्याय। ओम श्री कृष्ण परमात्मने नमो नमः।